ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 70तमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे सर्वादौ अस्माभिः त्रयस्त्रयः इत्यत्र तत्र प्रियत्रीणामिति प्रयोगो वा प्रियत्रयाणामिति वा प्रयोगः तस्मिन् विषये तत्र विचारः पठितः। वस्तुतस्तु प्रियत्रयाणाम् इत्येव भवति इति। तत्र प्रियत्रयाणामिति प्रयोगः भवति, प्रियत्रीणामिति न भवति इत्येतन्निमित्तं भाष्यस्य तत्र प्रामाण्यमादाय व्याख्यात्रा चर्चा कृता। तत्र उक्तं यत् गौणमुख्यन्यायः अत्र न प्रवर्तते, तस्य पदकार्ये एव प्रवृत्तिः भवति। अतएव उपसर्जनानां सर्वनामत्वप्रतिषेधः आरब्धः वार्तिककृता। अतएव च प्रियतिस्र इत्यादौ तिस्रादयः भाष्य उदाहृताः सङ्गच्छन्ते इत्यन्यत्र विस्तरः इत्यादयः युक्तयः प्रदत्ताः। ताश्च अस्माभिः पठिताः। तदनन्तरं द्विशब्दविषये विशेषः पठितः। द्विशब्दः नित्यं द्विवचनान्तः भवति। तत्र द्विशब्दे यः अन्ते इकारः अस्ति तस्य स्थाने अकारादेशः भवति। त्यदादिनामः इति सूत्रं तदर्थं वर्तते। अतः तस्य च सूत्रार्थः अस्माभिः दृष्टः। येषाम् अकारः अन्तादेशः स्यात् विभक्तौ इति। ततश्च द्विपर्यन्तानामेवेष्टिः इति वार्तिकं भाष्यवार्तिकमपि दृष्टं। नाम त्यदादिगणे तत्र त्यद् इति शब्दादारभ्य द्विशब्दान्तानि शब्दस्वरूपाणि एव ग्राह्यानि। ततः अग्रे ये शब्दाः तत्र वर्तन्ते गणे तेषां त्यदादिगणे अन्तर्भावः न भवति इति उक्तं। किमर्थं ततः अग्रिमाणामपि तत्र त्यदादित्वं नापेक्षितम् अथवा त्यदादिगणे अन्तर्भावः नापेक्षितः। तत्र भवच्छब्दमादाय अस्माभिः विप्रतिपत्तिः व्याख्यायां पठिता। अन्यथा भवा भवानो भवानः इत्यादीनि अनिष्टानि रूपाणि लब्धानि भवेयुः इति उक्तम्। ततः तत्र द्वौ द्वौ द्वाभ्यां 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 द्वयोः द्वयोः इत्यादीनि रूपाणि द्विशब्दस्य साधितानि। ततः तदेव भवान् भवन्तु भवन्तः इत्यादीनां प्रयोगाणां सिद्धिः स्यात् तदर्थं, नाम तत्र त्यदाद्यत्वं न स्यात् तदर्थं तत्र द्विपर्यन्तानामेवेष्टिः इति उक्तं। तदनन्तरं यदि तु द्विः कश्चन वर्तते तस्य नाम एव द्वि इति वर्तते, द्विः इति वर्तते, तर्हि तु तत्र त्यदादिनामः इति अन्तर्गणकार्यं तत्र न प्रवर्तते इति पठितां व्यवस्थां स्मारितवान् ग्रन्थकारः। ततश्च द्वौ अतिक्रान्तः इति अतिद्विः इत्यत्र उपसर्जनत्वं द्विशब्दस्य वर्तते। अतः संज्ञोपसर्जनीभूतास्तु सर्वादयः इति नियमः अत्रापि प्रवर्तते। अतः प्रकृतेपि अन्तर्गणकार्यम् अर्थात् त्यदादिनामः इति अन्तर्गणकार्यं यद् वर्तते तद् न प्रवर्तते इति भावः। प्राधान्ये तु द्विवचनत्वमेव भवति, अन्तर्गणकार्यं चापि प्रवर्तते इति तत्र परमद्वौ इत्यत्र अस्माभिः पठितं। ततश्च तत्र इकारान्तेषु अन्तिमः शब्दः स्वीकृतः औडुलोमि इति शब्दः। औडुलोम्नः अपत्यं पुमान् औडुलोमिः, अपत्ये पुमांसौ औडुलोमी
इति रूपद्वयं साधितं। बहुवचने तु औडुलोमयः इति रूपं न भवति, परन्तु उडुलोमाः इत्येव तत्र बहुवचने प्रयोगः भवति। तत्र उडुलोमन् इत्यस्मात् शब्दात् अप्रत्ययः भवति, नस्तद्धितेन अलोपः भवति। अतः बहुवचने रामशब्दवत् रूपाणि भवन्ति, एकवचने द्विवचने च हरिशब्दवत् रूपाणि भवन्ति इति तत्र अस्माभिः पठितम्। ततश्च अस्माभिः ईकारान्तानां नाम ईकारान्तपुल्लिङ्गशब्दानामपि आरम्भः कृतः। तत्र ग्रन्थकारेण ईकारान्तपुल्लिङ्गशब्देषु आदौ वातप्रमी इति एषः शब्दः स्वीकृतः वर्तते। तस्मिन् विषये अस्माभिः पाठस्य अन्ते व्याख्याम् आदाय इत्थं पठितम्, एतावत् पठितं यत् तत्र वातप्रमीशब्दः द्विधा। माङ्मानेति धातोः ई प्रत्ययान्तः क्विबन्तश्च। समीचीनं। तत्र प्रथमं व्युत्पादयति इति, नाम प्रथमस्य व्युत्पादनं करोति, नाम ई प्रत्ययान्तः यः वर्तते वातप्रमीशब्दः, अपि च क्वित् प्रत्ययान्तोऽपि वर्तते, तत्र प्रथमस्य व्युत्पादनं क्रियमाणं वर्तते वातप्रमीरित्यादिना इति। एतावान् विषयः अस्माभिः गतपाठे व्याख्यायां पठितः। तत्र अधुना वयम् अत्र अग्रिमस्य पाठस्य आरम्भं कुर्मः। दीर्घ ईकारान्तस्य शब्दस्य प्रथमं नाम दीर्घ ईकारान्तपुल्लिङ्गशब्दस्य प्रथमस्य शब्दस्य वातप्रमीतिशब्दस्य विचारम् आदाय, एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे अयम् एकसप्ततितमः पाठः अथवा एकसप्ततः पाठः आरब्धः भवति। समीचीनं। किं कथयति व्याख्याता पश्यन्तु। किदित्यनन्तरं निपात्यते इति शेषः, अर्थात् मूले या पङ्क्तिः इङ्गितीकृता वर्तते व्याख्यात्रः तद्विषये कथयन्नस्ति। मूले उक्तं खलु वातप्रमीरित्यादिना। मूले पश्यन्तु, वातप्रमीः इति उणादिसूत्रं वर्तते। इत्युणादिसूत्रेण माङः ई प्रत्ययः, एवं किल। नाम माने इति धातोः ई प्रत्ययः भवति। का स्थितिः जायते? मा ई इति स्थितिः जायते। अग्रे मूले किमुक्तं पश्यन्तु, स च कित्, नाम सः ई कित् भवति, तस्मिन् कित्वातिदेशः क्रियते, एवं खलु। ततः कथयति व्याख्याता, किदित्यनन्तरं निपात्यते शेषः मूले, स च कित् इति खलु उक्तं। तदनन्तरं तत्र निपात्यते इति अपि योजनीयं तत्र इति भावः, एवं खलु। स च कित् निपात्यते। ततः वातं प्रमिमीते इति वातप्रमीः इति। वातं तत्र कथयति व्याख्याता, मूले या पङ्क्तिः उक्ता, वातं प्रमिमीते इति वातप्रमीः, तत्र कथयति सर्वां प्रक्रियां कथयन्नस्ति। कथयति वातम् इत्युपपदे कर्तरि माङ् धातोः ई प्रत्यये, एवं खलु। वात् इति यथा कर्म तत्र कुम्भं करोति इति कुम्भकारः, तद्वद् उपपदसमासविषयः अस्ति अत्र। वातम् इत्युपपदे, नाम वातमिति द्वितीयान्ते उपपदे कर्तरि कर्तृर्थे माङ् इति धातोः ई प्रत्यये, एवं खलु। वात मा ई इति स्थितिः जायते। तत्र सुब्लुक् भवति, वात मा ई इति स्थितिः लब्धा भवति। वातम् इत्युपपदे कर्तरि माङ् धातोः ई प्रत्यय, वात मा ई इति स्थिते कथयति कित्वात्, नाम तस्य ई प्रत्ययस्य कित्वं
निपात्यते खलु इत्युक्तं खलु, मूले स च कित् इति खलु उक्तं। कित्वातिदेशः निपातितः तत्र भवति। कथयति कित्वात् आतोलोपे इति च इत्याल्लोपे, नाम तत्र वात मा इ इत्यवस्थायां मा इत्यत्र मकारोत्तरवर्ती यः आकारः वर्तते तस्य आकारस्य लोपः आतोलोपे इति च इत्यनेन क्रियते। परन्तु तस्य सूत्रस्य प्रवृत्तिः तदैव सम्भवति यदि परतः कित् प्रत्ययः कश्चन भवेत् इति। प्रकृते वातप्रमीः इति यद् उणादिसूत्रं वर्तते तेन कित्वम् अपि तस्य ई प्रत्ययस्य निपात्यते, अतः कित्परकत्वम् अस्ति एव। सम्यक्। तर्हि का स्थितिः जाता? वात म इ, तत्र प्र इति उपसर्गः अपि ग्राह्यः। वात इति उपपदे सति प्र उपसर्गात् मा धातोः ई प्रत्ययः इत्यपि अत्र किञ्चित् अवधानं कर्तव्यम्। सम्यक्। कथयति उपपदमतिङ् इति समासे। उपपदमतिङ् इत्यनेन सूत्रेण तत्र समासः विधीयते। तस्मात् सुबुत्पत्तौ नाम वातप्रमी इत्यस्मात् सुबुत्पत्तिः जायते, नाम सुप्रत्ययः भवति। सम्यक्। कथयति वातप्रमीरिति प्रथमैकवचनं, नाम प्रथमाविभक्तेः एकवचने, नाम सः सुप्रत्ययः भवति, तस्य ऋत्वं भवति स सजुषोरुः इत्यनेन तस्य खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गत्वं भवति। वातप्रमीः इति रूपं तत्र सिद्धं भवति। समीचीनम्। अग्रे तत्र उच्यते अङ्यन्तत्वान्न सुलोपः इति। एवं खलु, नाम वातप्रमी इत्यत्र यः ईकारः वर्तते सः तु ण्यन्तः नास्ति। नाम ङीप् ङीष् इति स्त्रीप्रत्ययत्रयस्य सकाशात् न लब्धः खलु वर्तते, वा न वा? अतः स्त्रीप्रत्ययस्य सकाशात् लब्धः एषः ईकारः नास्ति। अतः हल्ङ्याभ्यो दीर्घात् सुदिस्य पृक्तं हल् इति सूत्रमपि अत्र नैव प्रवर्तते। सम्यक्। अतः वातप्रमी विसर्गः अपि तत्र भवति। वातप्रमीः इति रूपं प्रथमाविभक्तेः एकवचने सिद्धं भवति। सम्यक्। कथयति अग्रे व्याख्याता अङ्यन्तत्वान्न सुलोपः इत्यतः अनन्तरं पश्यन्तु किं कथयति। एतदर्थमेव हल्ङ्यादिसूत्रे सत्यपि दीर्घग्रहणे ङीपग्रहणम् इति भावः इति। नाम तत्र दीर्घात् इति अस्माभिः ग्रहणं कृतं खलु, तस्य यद्यपि प्रयोजनं दृष्टं, तस्य प्रयोजनस्य वस्तुतः स्थलम् अत्र वर्तते। यदि तत्र दीर्घात् इति ग्रहणं न क्रियेत, ज्ञापोः एव ग्रहणं यदि क्रियेत, नैव ज्ञापोः एव ग्रहणं क्रियेत, दीर्घात् इत्यस्य ग्रहणं यदि न क्रियेत इति वा, अथवा किमुक्तम् अत्र दीर्घग्रहणं ङीपग्रहणम् इति, सत्यपि दीर्घग्रहणे ङीपग्रहणम् इति भावः। आमामां, दीर्घग्रहणमेव यदि क्रियेत, ङीपग्रहणं यदि न क्रियेत, एवं खलु, तर्हि प्रकृते दीर्घात् परस्यापि सोर्लोपः स्यात्। क्व? वातप्रमीसु इत्यवस्थायां। तर्हि यदि अत्रापि दीर्घत्वात् सोर्लोपः स्यात् तर्हि अपेक्षितं रूपं न लभ्येत। किं रूपं लभ्येत? वातप्रमी इति सुरहितं रूपं लभ्येत, यथा स्त्रीलिङ्गेषु रूपं श्रूयते। किं? नदी, गौरी इत्यादीनि रूपाणि यथा तत्र श्रूयन्ते तद्वद् अत्रापि रूपाणि तथैव श्रूयेरन्। तानि च अनिष्टानि स्युः, भवन्ति एव। एवं खलु, अतः तत्र सत्यपि दीर्घग्रहणे ङीपग्रहणं कृतम् इति। दीर्घः कः अपेक्षितः? ङी एव, आप् एव, न तु अन्यः दीर्घः इति। तत्र ज्ञापोः ग्रहणस्य तु प्रयोजनमस्माभिः निष्कौशाम्बिः अतिखट्वः इत्यादिषु दृष्टमेव।
एवं खलु। अथवा नदीगौरी इत्यादिषु दृश्यते एव दीर्घात् इत्यस्य च प्रयोजनम् अस्माभिः तत्र तेषु प्रत्युदाहरणेषु निष्कौशाम्बीः अतिखट्वः इत्यादिषु दृष्टम् एवं खलु। अग्रे कथयति दीर्घादिति दीर्घाज्जसि दीर्घाज्जसि च इति मूले पश्यन्तु। सूत्रं पूर्वम् अस्माभिः पठितं विश्वपाशब्दनिरूपणवेलायाम् अस्य सूत्रस्य अस्माभिः मूले एव पठनं कृतं वर्तते। दीर्घाज्जसि इचि च परतः तत्र पूर्वसवर्णदीर्घो न भवति इति पूर्वसवर्णदीर्घस्य अयं निषेधः भवति। समीचीनं। ततः तत्र अग्रे उच्यते वातप्रमी औ इति स्थिते, नाम दीर्घाज्जसि च इति सूत्रमत्र कुतः स्मर्यमाणं वर्तते? द्विवचनस्य बहुवचनस्य च रूपं साधनीयं वर्तते प्रथमायां। सम्यक् कथयति वातप्रमी औ इति स्थिते दीर्घाज्जसि च इति पूर्वसवर्णदीर्घे निषिद्धे, नाम पूर्वसवर्णदीर्घः अत्र प्राप्तः आसीत् परन्तु तस्य निषेधः भवति दीर्घाज्जसि च इत्यनेन। कथयति इको यणचि इति यणि, इको यणचि इत्यनेन यण एव भवति एवं खलु। तर्हि वात् प्रम्यौ इति रूपम् इत्यर्थः। प्रथमाविभक्तेः द्विवचने वातप्रम्यौ इति रूपं भवति। समीचीनं। ततः बहुवचने हे तत्र वातप्रम्यः इति रूपं भवति। तत्रापि तदेव वातप्रमी जस् इत्यस्य अवशिष्यते अस्, वातप्रमी अस् इत्यवस्थायां तदेव पूर्वसवर्णदीर्घः प्राप्तः भवति परन्तु दीर्घाज्जसि इत्यनेन पूर्वसवर्णदीर्घस्य निषेधः क्रियते, अतः यण एव भवति। वातप्रम्य अस् वातप्रम्यस् सस्य ऋत्वविसर्गे सति वातप्रम्यः इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः तत्र सम्बोधनविषये अस्ति चर्चा क्रियमाणा। कथयति हे वातप्रमीः इति सम्बोधने इदमेव तत्र विसर्गस्य श्रवणं भवत्येव इत्युच्यते। सम्यक्। तत्र कथयति दीर्घान्तत्वात्, नाम वातप्रमी शब्दे दीर्घः वर्तते अन्ते, ह्रस्वस्य गुणः इति न, नाम ह्रस्वस्य गुणः इत्यस्य प्रवृत्तिरेव न भवति, यतः तेन सूत्रेण तु ह्रस्वस्य एव गुणः क्रियते वा न वा, न तु दीर्घस्य। एवं किल। अतः गुणः एव न जातः तर्हि एकारः तत्र न लभ्यते, न च तत्र ह्रस्वः वर्तते, अतः एङ्ह्रस्वात् सम्बुद्धेः इत्यस्य तत्र प्रवृत्तिः न भवति, येन सोर्लोपः स्यात्। एवं खलु। ततः द्विवचने तु प्रथमाविभक्तेः द्विवचनवदेव रूपं वातप्रम्यौ वातप्रम्यः। आम्, सम्बोधने अपि प्रथमावदेव रूपं वर्तते, भेद एव नास्ति। वातप्रमीः वातप्रम्यं वातप्रम्यः इति प्रथमा, सम्बोधनप्रथमायां तु वातप्रमीः वातप्रम्यं वातप्रम्यः इमानि एव रूपाणि, भिन्नानि रूपाणि तु न सन्त्येव। सम्यक्। इदानीं द्वितीया विभक्तिः तत्र वर्तते। द्वितीया विभक्तिविषये कथयन्नस्ति ग्रन्थकारः। किं कथयन्नस्ति इति चेत् तत्र पश्यन्तु। हे नैव अमीति व्याख्याता तत्र इङ्गितं कुर्वन्नस्ति अमीति। मूले पश्यन्तु अमीपूर्वः वातप्रमीं वातप्रम्यं वातप्रमीन् इति द्वितीया विभक्तिः तत्र उक्ता वर्तते मूले। तत्र व्याख्याता कथयति वातप्रमी अम् इति स्थिते अमिपूर्वः इति पूर्वरूपे वातप्रमीम् इति रूपमित्यर्थः। एवं खलु।
अजन्तात् अकोम्यचि परतः पूर्वरूपं भवति इति खलु अस्माभिः पठितम्। अतः तत्र अमिपूर्वः इत्यनेन पूर्वरूपं भवति वातप्रमी अम्। ईकार अकारयोः स्थाने ईकारः एव भवति, अथवा वातप्रमीम् वातप्रमीम् इत्येव रूपं तत्र भवति इति भावः। समीचीनं। तत्र कथयति व्याख्याता अग्रे, नाम वातप्रमी अम् इत्यत्र विशेषं कथयन्नस्ति। एरनेकाचः इति यणतु न, एरनेकाचो संयोगपूर्वस्य इति तत्र अचिरेण अस्माभिः एकं सूत्रम् अग्रे पठिष्यते। अत्र अजन्तेष्वेव वयं तत्सूत्रं पठिष्यामः। तस्य अर्थः कः? तस्य अर्थः नाम धात्ववयवसंयोगपूर्वो न भवति यः इवर्णः, तदन्तः यः धातुः, तदन्तस्य अनेकाचः अङ्गस्य यणस्याद् अजादौ प्रत्यये परतः इति तस्य अर्थो भवति। यद्यपि विस्तरेण अग्रे पठिष्यते अस्माभिः, यदि पूर्वं भवतां तस्य सूत्रस्य किञ्चिद्वा परिचयः वर्तते तर्हि व्याख्यातुः एषा पङ्क्तिः पूर्णतया अत्र अवगन्तुं शक्यते। अन्यथा एरनेकाचो इति सूत्रं पठित्वा तत् सम्यक् अवगत्य पुनः अस्याः पङ्क्तेः भवन्तः अवगमनं कर्तुं शक्नुवन्ति। तथापि वदामि, कथयति इति यणतुना। तेन यणतु अत्र न क्रियते। कुतः? ई प्रत्ययान्तस्य धातुत्वाभावात् इति। नाम ई प्रत्ययान्तता यस्य वर्तते, कस्य वर्तते? वातप्रमी इति शब्दस्य ई प्रत्ययान्तता वर्तते, तस्य धातुत्वं नास्ति। एरनेकाचो इत्यनेन यण यदि कर्तव्यः तर्हि तु तत्र ई प्रत्ययान्तस्य धातुत्वम् अपेक्षितं भवति। तच्च कथं लभ्यते, कानि तानि उदाहरणानि भवन्ति, तत्सर्वं वयम् अग्रे द्रक्ष्यामः। समीचीनं। ततः कथयति वातप्रमीन् इति। तत्र मूले वातप्रमीन् इति द्वितीयाविभक्तेः बहुवचनस्य प्रयोगः उक्तः वर्तते। तत्र वातप्रम्यौ इति अपि मूले प्रयोगः अस्ति, परन्तु तत्र तु विशेषः नास्ति। यथा तत्र प्रथमाविभक्तेः द्विवचने अस्माभिः प्रयोगः साधितः किल, तद्वदेव अत्रापि प्रथमाविभक्तेः द्विवचने द्वितीयाविभक्तेः द्विवचने वातप्रम्यौ इत्येव रूपं भवति। बहुवचने तु वातप्रमीन् इति भवति। तत्र कथयन्नस्ति पूर्वसवर्णे दीर्घे एवं खलु, अत्र पूर्वसवर्णदीर्घस्य निषेधः नास्ति। वातप्रमी अस्, अस् अर्थात् शसः सकाशात् लब्धः अस्। वातप्रमी अस् इत्यवस्थायां पूर्वसवर्णदीर्घः भवति, पूर्वपरयोः स्थाने पूर्वसवर्णदीर्घ एकादेशः भवति, वातप्रमीस् इति स्थितिः जायते। ततः कथयति अग्रे तस्मात् छसः इति नत्वं, तस्मात् छसो नः पुंसि इत्यनेन सूत्रेण तत्र नत्वं भवति। अतः वातप्रमीस् इति तत्र सिद्धं भवति। नैव सकारस्य नकारः भवति, वातप्रमीन् इति रूपं तत्र सिद्धं भवति। णत्वप्रसङ्गः तु अत्र नास्ति। समीचीनं। ततः एषा तु द्वितीया विभक्तिः। अधुना तावत् तत्र तृतीया विभक्तिविषये अस्ति अग्रे विशेषः उच्यमानः। तत्र प्रयोगः वर्तते वातप्रम्या। वातप्रम्या इति तृतीया विभक्तेः एकवचने भवति। वातप्रमी आ, टा इत्यस्य आ अवशिष्यते। अत्रापि यण एव भवति केवलः। तर्हि वातप्रम्या, वातप्रम् य आ, वातप्रम्या इति रूपं सिद्धं भवति। समीचीनम्। अग्रे कथयति अघित्वात् आङ्गोनास्त्रियाम् इति नाभावस्याभावे यण इति। नाम प्रकृते आङ्गोनास्त्रियाम् इत्यस्य सूत्रस्य प्रवृत्तिः न भवति। कुतः? यथा घिसंज्ञा नास्ति, शेषो घ्यसखि, घिसंज्ञा ह्रस्व इकारान्तानाम् उकारान्तानामेव च उक्ता किल, प्रकृते घिसंज्ञा नास्ति। घिसंज्ञा न भवति इति कृत्वा टा स्थाने
न इति आदेशः अपि न भवति, अपि तु प्रकृते केवलः यण् एव भवति। अतः वातप्रम्या इति रूपं सिद्धं भवति। समीचीनं। द्विवचने वातप्रमीभ्यां मूले दत्तमस्ति रूपम्, एवं किल। बहुवचने वातप्रमीभिः इत्यपि रूपं तत्र अस्माभिः ज्ञेयम्। मूले तु तत्र तानि तानि एव रूपाणि दत्तानि वर्तन्ते, येषु कश्चन विशेषः वर्तते। सम्यक्। अग्रे अपि तथैव करिष्यते ग्रन्थकारेण। अग्रे कथयति, अघित्वात् ङेङसि ङस्सु, एवं किल। नाम घिसंज्ञा न भवति अस्य इति कृत्वा ङे प्रत्यये परतः ङसि प्रत्यये परतः ङस् इति प्रत्ययश्च यदा परतः भवति तदा घेर् इति गुणो न। अत एव ततः पूर्वं किमुक्तवान्, वातप्रम्ये इति। मूले पश्यन्तु, वातप्रम्ये ङे प्रत्ययः भवति, तस्य ए अवशिष्यते, केवलः यण्, वातप्रम्ये इति रूपं भवति। तर्हि चतुर्थी द्विवचने वातप्रमीभ्यां, चतुर्थी बहुवचने वातप्रमीभ्यः, एवं रीत्या रूपाणि भवन्ति। पञ्चमी विभक्तेः एकवचने तत्र वातप्रम्यः इति, वातप्रम्यः वातप्रमीभ्याम् इति रूपद्वयम् उपरि दत्तं वर्तते। चतुर्थ्याः अपि रूपद्वयमेव दत्तं मूले, किं, वातप्रम्ये वातप्रमीभ्याम्, एवं खलु। पञ्चम्याः रूपं वातप्रम्यः इति एकं दत्तं वर्तते। तत्रैव कथयन्नस्ति व्याख्याता, अघित्वात् ङेङसि ङस्सु। नाम एते यदा परतः भवन्ति ङितः, घेर् इति गुणो न, घेर् इत्यनेन गुणः न भवति। अतः पञ्चमी विभक्तेः एकवचने अपि केवलः यण् एव, वातप्रमी अस्, यणि सति वातप्रम्यस्, सुप्रत्ययः सस्य ऋत्वविसर्गः सति वातप्रम्यः इति रूपं भवति। अग्रे मूले किं कथयति, वातप्रमीभ्याम् अर्थात् पञ्चमी द्विवचनस्य रूपं। पञ्चमी बहुवचने तु वातप्रमीभ्यः इति रूपमपि ज्ञातव्यम्। पुनः षष्ठी विभक्तेः एकवचने पुनः रूपं कथयन्नस्ति मूले, पश्यन्तु, किं, वातप्रम्यः, ङस् प्रत्ययः परतः भवति, तत्रापि रूपे भेदः नास्ति, अस् एव अवशिष्यते, अतः केवलः यण् एव भवति, वातप्रम्यः इति, एवं किल। ततः तत्र षष्ठीविभक्तेः द्विवचनस्य रूपं दत्तं मूले, किं, वातप्रम्योः, वातप्रमी ओस्, अत्रापि केवलः यण् एव, वातप्रम्य ओस्, वातप्रम्योस्। ततः सस्य ऋत्वविसर्गे सति वातप्रम्योः इति रूपं सिद्धं भवति। सम्यक्। ततः वातप्रम्याम् इति सप्तमी विभक्तेः तत्र बहुवचन नैव षष्ठीविभक्तेः बहुवचनस्य रूपं दत्तमस्ति। किं, वातप्रम्यां कथयति, आमि यणादेशे रूपं, वातप्रमी षष्ठीविभक्तेः बहुवचने कः प्रत्ययः, आम् इति प्रत्ययः भवति, वातप्रमी आम्। तदनन्तरं वातप्रमी इत्यत्र यः ईकारः, तस्य स्थाने इको यणचित्यनेन यकारः भवति, वातप्रमय आम्, वातप्रम्याम् इति रूपं सिद्धं भवति, यणादेशः तत्र भवति। अग्रे उच्यते दीर्घत्वान्ननुटु, एवं खलु। नाम तत्र ह्रस्वनद्यापो नुट् इति खलु उच्यते। अतः प्रकृते दीर्घः वर्तते एषः ईकारः, अतः तस्य दीर्घत्वं वर्तते इति कृत्वा नुडागमः प्रकृते न भवति। सम्यक्। अपि च तत्र ह्रस्वनद्यापः नुट् इति खलु उक्तम्। नदीसंज्ञा अपि वातप्रमीशब्दस्य नास्ति। कुतः? यतः यूस्त्र्याख्यौ नदी इत्यनेन सूत्रेण नित्यस्त्रीलिङ्गस्य दीर्घ ईकारान्तस्य दीर्घ ऊकारान्तस्य एव नदीसंज्ञा उच्यते। अतः प्रकृते नदीसंज्ञा अपि नास्ति, आबन्तता अपि अस्य नास्ति। अतः आबन्तता अपि नास्ति इति कृत्वा प्रकृते नुटः प्रवृत्तिः न भवति। सम्यक्।
अतएव दीर्घत्वान्ननुट् इति मूले उक्तं। दीर्घत्यान्ननुट् इति मूले मम पुस्तके पाठः भ्रष्टः अस्ति। तं पाठं भवन्तः सम्यक् करिष्यन्ति एव, यदि भवतां पाठे अपि दोषः अस्ति। अन्यथा दीर्घत्वान्न नुट् इति एव सम्यक्, तत्र दीर्घत्यान्न नुट् इति जातम् अस्ति, तत् सम्यक् कर्तव्यम्। अस्तु, ततः ङौ तु सवर्णदीर्घः इति, परन्तु किं कथयति व्याख्यायाम् इतोपि दीर्घत्वान्न नुट् इत्यतः अग्रे कथयति ह्रस्वनद्यापः इति ह्रस्वग्रहणादिति भावः। अस्तु, तर्हि षष्ठी विभक्तेः बहुवचने तत्र वातप्रम्याम् इत्येव रूपं भवति। सम्यक्। अग्रे कथयति ङौ तु सवर्णदीर्घः, नाम ङि प्रत्ययः यदा परतः भवति तदा तु सवर्णदीर्घः केवलः भवति। कथयति तत्र मूले रूपं कथयति वातप्रमी, नाम सप्तमी विभक्तेः एकवचनस्य विषयः एषः। तर्हि वातप्रमी इति स्थिते परत्वात् यणादेशं बाधित्वा, एवं खलु, परत्वात् यणादेशः यः वर्तते तं प्रबाध्य सवर्णदीर्घे वातप्रमी इति रूपं, नाम सवर्णदीर्घः प्रकृते परत्वात् प्रवर्तते इति भावः। ततः कथयति अघित्वात् इदुदन्तत्वाभावाच्च, नाम घिसंज्ञा नास्ति अस्य शब्दस्य, पुनः अघित्वात् इदुदन्तत्वः, नाम इदुदन्तत्वमपि नास्ति, उदन्तत्वमपि अस्य सूत्रस्य नास्ति। अतः कथयति अच्चघेः इति औत् इति च न भवति। अच्चघेः इत्यनेन ङेः स्थाने औदादेशः ईकारस्य च अकारादेशः खलु क्रियते स्म, तदुभयमपि कार्यम् अच्चघेः इत्यनेन न भवति। औत् इत्यनेन ङेः औदादेशः क्रियते, तदपि अत्र न भवति, एवं खलु। अतः वातप्रमी इति सप्तमी विभक्तेः एकवचने रूपं भवति इति। समीचीनं। तत्र सप्तमी विभक्तेः द्विवचने रूपं दत्तमस्ति मूले वातप्रम्योः। ओसि सति यथा षष्ठी द्विवचने रूपं साधितं तद्वत् वातप्रम्योः इत्यपि रूपं सिद्धं भवति। बहुवचने वातप्रमीषु, सु इति प्रत्ययः तस्य आदेशप्रत्यययोः, नाम सुप् इत्यस्य सु इति अवशिष्यते इति भावः। आदेशप्रत्यययोः इत्यनेन सूत्रेण तत्र सकारस्य षत्वं भवति। वातप्रमीषु इति रूपं सिद्धं भवति। एवञ्च सप्तमी एषा। अतः सम्बोधनसहितानां सप्तविभक्तीनां रूपाणि अस्माभिः दृष्टानि। सम्यक्। व्याख्याता सप्तमी विभक्तेः एकवचनविषये वातप्रमी इति यत् रूपम् अस्माभिः दीर्घ ईकारान्तमेव भवति इति यत् साधितं तद्विषये कथयन्नस्ति। किम्? वस्तुतस्तु ईदूतौ च सप्तम्यर्थे इति सूत्रे सप्तम्यन्तम् ईदूदन्तं लोके नास्ति। अतः सोमो गौरी अधिष्ठितः मामकीतनु इति वेदे एव तदुदाहरणम् इति भाष्यविरोधात् वातप्रमी इति सप्तम्यन्तस्य लोके प्रयोगः न इत्यनुमीयते इति शब्देन्दुशेखरे स्पष्टम्। नाम दीर्घ ईकारान्तस्य सप्तम्यन्तस्य प्रयोगः लोके नास्ति, प्रयोग एव नास्ति इति तत्र भाष्यं दृष्ट्वा ज्ञायते, अन्यथा भाष्यविरोधो भवति। एवं किल। सोमो गौरी अधिष्ठितः मामकीतनु इति वेदे एव तस्य उदाहरणं सप्तम्यन्तस्य सम्भवति, दीर्घ ईकारान्तस्य इति शेखरे नागेशभट्टः कथयति। परन्तु भट्टोजिदीक्षितेन तु तत्र सप्तम्यन्तः प्रयोगः लोकेऽपि स्वीकृतः दृश्यते। अत एव मूले तत्र व्याख्यातः च सः प्रयोगः प्रयुक्तश्च। समीचीनम्। इति वातप्रमी इति दीर्घ ईकारान्तशब्दस्य विशेषः अत्र भवति। ततः तत्र
अग्रे सूत्रं वर्तते। तत्र अस्माभिः पपीः इति रूपं साधनीयं वर्तते, ययीः इति अपि रूपं साधनीयं वर्तते। तद्विषये कथयति, मूले कथयति, पश्यन्तु किम्। एवं ययी पपी, ययी पप्यादयः, नाम ययी इति दीर्घ ईकारान्तः यः शब्दः वर्तते, अपि च पपी इति च यः दीर्घ ईकारान्तः शब्दः वर्तते, इत्येवमादयः शब्दाः अपि एवं रीत्या सिद्ध्यन्ति। तत्र ययी शब्दः कथं सिद्ध्यति एतस्मिन् विषये कथयन् अस्ति। मूले पश्यन्तु आदौ, ततः व्याख्यानं प्रति आगच्छामः। यान्त्यनेन इति ययीः मार्गः, येन यान्ति गमनं कुर्वन्ति, सः मार्गः ययीः इत्युच्यते। तत्र ययी इति शब्दः वर्तते, एवं खलु। अतः तत्र ययी शब्दः ईकारान्तः वातप्रमेवत् तस्य रूपाणि भवन्ति। पपी शब्दविषये कथयति, पाति लोकम् इति पपीः सूर्यः, नाम लोकं पाति नाम रक्षति। सूर्यस्य यदि प्रकाशः न स्यात् तर्हि लोके किमपि सम्भवं न स्यात्। अतः पाति लोकं यः सः पपीः भवति इत्युक्तम्। सम्यक्। तत्र कथम् अनयोः रूपसिद्धिः भवति एतदर्थम् उणादिसूत्रमेकं मूले दत्तं। तत्र व्याख्याता इङ्गितं कुर्वन् अस्ति। यापोरिति मूले पश्यन्तु। यापोः किद्वे च कथयति अग्रे, यापोः किद्वे च इति औणादिकसूत्रं, नाम उणादिषु पठितं सूत्रं भवति, एवं किल। मूले उक्तम् इति ई प्रत्ययः, नाम एतेन ई प्रत्ययो भवति इति भावः। कथयति अग्रे, या धातोः पा धातोश्च ई प्रत्ययः सः कित्, यथा वातप्रमी इत्यत्र विहितः तद्वत्, एवं खलु। सः कित् प्रकृतिभूतयोः द्वित्वं च इत्यर्थः, नाम प्रकृतिः या वर्तते तस्याः द्वित्वं भवति, एवं किल। या ई पा ई इति उभयत्र स्थितिः लभ्यते, एवं किल। कथयति, कित्वात् आतोलोप इति च इति आल्लोपः। या इत्यत्र अन्ते यः आ अस्ति द्वितीयस्य या इत्यस्य, तस्य लोपः। एवमेव पा इत्यत्र द्वितीयस्य पा इत्यस्य यः आ अस्ति तस्य लोपः। का स्थितिः जायते, या य ई पाप ई अभ्यासः ह्रस्वः इति एकं सूत्रमष्टाध्याय्यां पठिष्यते अग्रे। तेन अत्र अभ्यासस्य ह्रस्वः भवति। नाम द्वयोः मध्ये यः प्रथमः तस्य अभ्यासः भवति, यः पूर्वः तस्य अभ्यासः इति नाम भवति। अतः उभयत्र यः आकारः वर्तते, प्रथम या प्रथम पा इत्यस्य च, तस्य ह्रस्वः भवति। य यु ई ययी प पु ई पपी इत्येवं रीत्या एतत् शब्दद्वयम् अपि अत्र सिद्धं भवति। समीचीनं। ततः कथयति अग्रे, तर्हि ईकारान्तशब्दद्वयम् इदमपि अत्र उक्तम्। अग्रे तत्र कथयति, कुय्वन्तवातेति। तत्र भवन्तः स्मरेयुः, पूर्वमुक्तं वातप्रमेयशब्दः द्विधा वर्तते। एकः यः साधितः अस्माभिः माङः, तत्र वात् इति उपपदे सति प्र उपसर्गात् माङ् इति धातोः ई प्रत्यये सति वातप्रमी इति रूपमेकं सिद्धं भवति, एवं खलु। वातप्रमीः नाम तदेव, तस्य अर्थः भवद्भिः कोशे यदि अवलोक्येत अथवा अत्रापि व्युत्पत्तिं पुरस्कृत्य अर्थचिन्तनं यदि क्रियेत तदा ज्ञातं भवति, यः व्यजनेन वायोः चालनं करोति अथवा वायोः प्रदानं करोति राज्ञः कृते अथवा स्वामिनः कृते, सः वातप्रमीः इति भवति। तर्हि एकः व्युत्पत्तिप्रकारः औणादिकस्य ई प्रत्ययस्य योजनेन अस्माभिः दृष्टः वातप्रमी इत्यत्र।
तस्य रूपाणि अपि दृष्टानि। तत्र उक्तं व्याख्यायां कुवन्तोऽपि एकः वर्तते। वातप्रमीशब्दः कुवन्तोऽपि अपरः वर्तते, एवं खलु। अतः क्विप् प्रत्यान्ततया अपि वातप्रमीशब्दस्य रूपसिद्धिः अधुना उच्यमाना वर्तते। किञ्च क्विप् प्रत्ययान्तस्य वातप्रमी इत्यस्य शब्दस्य रूपेषु अपि क्वचित् भेदः भविष्यति। तच्च अधुना अस्ति अत्र चर्च्यमानं। कुवन्तवातेति मूले पश्यन्तु। कुवन्तवातप्रमीशब्दस्य तु अमिषसि गौञ्च विशेषः, एवं खलु। नाम कुवन्तवातप्रमीशब्दः यः वर्तते तस्य तु अम् प्रत्यये परतः शस् प्रत्यये परतः ङि प्रत्यये परतश्च विशेषः वर्तते। परन्तु सः शब्दः कथं सिद्ध्यति इति व्याख्यात्रा अस्ति उच्यमानं। तत्र पश्यामः किं कथयति। माङ् माने इत्यस्मात् कर्तरि क्विपि, क्विप् च वयं कर्तरि क्विप् विधानम् अग्रे कृदन्तेषु पठिष्यामः, कृत्सु पठिष्यामः। कथयति कर्तरि क्विपि गुमास्था, तत्र प्र इति उपसर्गः अपि स्वीकर्तव्यः। वातम् इति द्वितीयान्तम् उपपदमपि पूर्वपदेव स्वीकर्तव्यं। वात प्र मा इति अवस्थायां कर्तरि क्विप् प्रत्ययः भवति, सः सर्वलोपं प्राप्नोति। कथयति घुमास्था इति ईत्वे, घुमास्थागापाजाति घुमास्थागापाजाति सांहलि इत्यनेन सूत्रेण धातोः आकारस्य ईत्वं भवति। क्विपः तु सर्वलोपः भवति। अतः वातप्रम ई वातप्रमी शब्दः सिद्धः भवति इति केचित्, इति केचन कथयन्ति। परन्तु तन्न इति कथयन्नस्ति अग्रे। तथा न, क्विबन्तः शब्दः तथा न सिद्ध्यति, तन्न इत्युच्यते। कुतः न कथयति। ईत्वम् अवकारादौ इति वार्तिकविरोधात्। नाम घुमास्थागापाजाति सांहलि इत्यनेन ईत्वं तदैव शक्यते यदि परतः वकारादिः प्रत्ययः नास्ति। ईत्वम् अवकारादौ, क्विप् इति वकारादिप्रत्ययः वर्तते खलु। आं, सः भिन्नः विषयः यत् तस्य वकारस्यापि वेरप्रुक्तस्य इत्यनेन सूत्रेण पश्चात् लोपः क्रियते। परन्तु तत्र अनुबन्धविनिर्मुक्ततया तु क्विपः व इत्येव खलु अवशिष्यते। तस्यापि पश्चात् लोपं कुर्मः, सः भिन्नः विषयः। परन्तु सः प्रत्ययः वकारादिः। अतः वकारादिप्रत्यये परतः घुमास्थागापा इति ईत्वं न प्रवर्तते इति तत्र उच्यते। समीचीनम् इति वार्तिकविरोधात्। अग्रे कथयति। तर्हि कथं रूपसिद्धिः भवेत् वातप्रमी इति शब्दस्य क्विपः पक्षे इति चेत् तत्र उच्यते। अत्र माङ् धातुरेव नास्ति, अत्र भिन्नः धातुः ग्राह्यः। कः? मीङ् हिंसायां। कथयति इति मी धातुः, अत्र मी इति धातुः स्वीक्रियते, एवं खलु। धातूनाम् अनेकार्थत्वात् अथवा उपसर्गयोजनात् तत्र तदेव वातस्य यः प्रदाता चालकः व्यजनादिना यः वातं करोति सः वातप्रमीः इति अर्थः तत्र स्वीकर्तव्यः। हिंसार्थस्तु सर्वात्मना तत्र न स्वीकर्तुं शक्यते। यतः वातप्रमी शब्दः यस्मिन् अर्थे प्रयुज्यमानः वर्तते सः अर्थः आदौ अत्र अस्माभिः साधनीयः भवति। अस्तु, कथयति मीङ् हिंसा, मीञ् हिंसायाम् इति मी धातुः, मीञ् इति धातोः कः अवशिष्यते? मी इत्येव अवशिष्यते, एवं खलु। इति मी धातोः क्विपि तु वातप्रमीशब्दो निर्बाधः। ततः तावदेव वात इति उपपदे सति प्र उपसर्गपूर्वकात् मी धातोः ञकारस्य इति संज्ञा भवति, वातप्रमी इति भवति। वातप्रमी इति यः शब्दः, तस्मात् शब्दात् तत्र क्विप् यः भवति सः सर्वलोपं प्राप्नोति, वातप्रमी इति सिद्ध्यति, तावदेव। तत्र यः कोऽपि क्लेशः नास्ति। तत्र आकारस्य ईत्वं कर्तुमिति नास्ति। कुतः? यथा धातौ एव तत्र ईकारः पूर्वमेव वर्तते इति। ततः
आम् तत्र मूले भवन्तः स्मरन्ति पश्यन्तु किमुक्तम् अमिषसि ङौ च विशेषः तर्हि प्रथमायां विभक्तौ तु रूपं समानं यथा ई प्रत्ययान्तस्य साधितानि रूपाणि तद्वदेव अत्रापि प्रथमायां विभक्तौ वातप्रमीः वातप्रम्यौ वातप्रम्यः इत्येवं रीत्या रूपाणि भविष्यन्ति समीचीनम् आं ततः पूर्वं सम्बोधने अपि रूपाणि अत्र अवधेयानि सम्बोधने अपि पूर्ववदेव हे वातप्रमीः हे वातप्रम्यौ हे वातप्रम्यः इत्येवं रीत्या रूपाणि सम्बोधने अपि ज्ञेयानि सम्यक् अग्रे कथयति अमि पूर्वरूपं शशिपूर्वसवर्णदीर्घञ्च बाधित्वा परत्वात् एरनेकाचः इति यण ईकारान्तधातुत्वाभावादिति भावः ततः पूर्वं किम् उक्तवान् व्याख्याता वक्ष्यमाणः यणिति मूले पश्यन्तु तत्र वातप्रम्यं द्विवचने द्वितीयाविभक्तेः एकवचने किं रूपं मूले दत्तं वातप्रम्यं कथं वातप्रमी तर्हि तत्र किं भवति वातप्रमी इत्यत्र यः ईकारः अस्ति तस्य यणादेशः भवति वातप्रम्य वातप्रम्यं मेलनेन वातप्रम्यम् इति रूपं सिद्धं भवति परन्तु ई प्रत्ययान्तस्य तु अस्माभिः तत्र यण न कृतः तत्र किं कृतं तत्र अस्माभिः अमिपूर्वः इत्यनेन पूर्वरूपं कृतम् अतः वातप्रमीम् इति रूपं तत्र वयं साधितवन्तः परन्तु अत्र अस्ति रूपे भेदः समीचीनं ततः किमुक्तं तत्र प्राक्तनपङ्क्तौ अमिषसि ङौ च विशेषः द्विवचने तु वातप्रम्यौ इत्येव अत्र रूपं समीचीनं बहुवचने पुनः अत्र शसि सति पुनः अत्र रूपं पूर्वम् अस्माभिः किं साधितं वातप्रमीन् परन्तु अत्र किं रूपं मूले दत्तमस्ति वातप्रम्यः अत्रापि यण एव भविष्यति वातप्रम्यः इति रूपं विपः पक्षे सप्तमी विभक्तेः च एकवचने तत्र अस्माभिः रूपं वातप्रमी इति साधितं प्रकृते तु यण भविष्यति वातप्रमी इ वातप्रम्य इ वातप्रम्मि इति रूपं सप्तमी विभक्तेः एकवचने भवति एवं खलु तत्र कथयन्नस्ति मूले एरनेकाचः इति वक्ष्यमाणः यण तत्र एरनेकाचो संयोगपूर्वस्य इत्यनेन सूत्रेण अग्रे यण वक्ष्यते तस्य अर्थः मया पूर्वमपि सकृदुक्तः पुनः उच्यते धात्ववयवसंयोगपूर्वो न भवति यः इवर्णः तदन्तः यः धातुः तदन्तस्य अनेकाचः अङ्गस्य यणजादौ यण आदेशः भवति अजादौ प्रत्यये परतः इति तस्य अर्थः तच्च सूत्रं वक्ष्यमाणम् अस्ति अग्रे पठिष्यते तत् सूत्रम् अतः अमि परतः शसि परतः ङौ च परतः यण एव भवति यदि तत्र क्विबन्त वातप्रमी शब्दपक्षे इति भावः तत्र कथयति पश्यन्तु व्याख्यातारम् अधुना अमिपूर्वरूपं शशिपूर्वसवर्णदीर्घञ्च बाधित्वा परत्वात् एरनेकाचः इति यण ईकारान्तधातुत्वादिति भावः इति अपि च ङौ अपि अत्र सवर्णदीर्घं प्रबाध्य एरनेकाचो संयोगपूर्वस्य इत्यनेन यण एव भवति इति भावः भवन्तः अत्र कुतः यण एव भवति इति एरनेकाचो संयोगपूर्वस्य इति सूत्रस्य पूर्णतया अवगमनात् परमेव अत्रत्यं विषयम् अवगन्तुं शक्ष्यन्ति सामान्येन यदि तस्य सूत्रस्य अर्थः बुद्धौ अस्ति तर्हि तु पूर्णतया अवगमनं भवति यतोहि तस्य एरनेकाचो संयोगपूर्वस्य इत्यस्य कृते धातोः अवयवभूतः ईकारः अपेक्षितः भवति प्रकृते वातप्रमी इति समग्रः शब्दः यद्यपि कृदन्तत्वात् प्रातिपदिकसंज्ञां प्राप्तवान् अस्ति परन्तु तस्य एकदेशः यः वर्तते मी इति तस्य यः ईकारः सः धातोः ईकारः वर्तते नाम सः धातुः पूर्वम् आसीत् मी इति धातोः सः ईकारः वर्तते तादृश ईकारस्य एरनेकाचो संयोगपूर्वस्य इत्यनेन सूत्रेण यण विधीयते एवं खलु
कुतः इको एणचि इत्यनेन यणन इति चेत् इको एणचि इत्यस्य बाधं कृत्वा तत्र अचिष्णुधातुर्वाङ्योर्यङ्मनो इति सूत्रं प्रवृत्तं भवति, परन्तु तत्सूत्रम् अपि प्रबाध्य तत्सूत्रस्यापि प्रबाधनाय तत्र एरनेकाचो संयोगपूर्वस्य इति सूत्रम् आरभ्यते। अतः तेन तत्र इयङादेशम् अपि प्रबाध्य यण क्रियते, तच्च वयम् अग्रे विस्तरेण पठिष्यामः। समीचीनम्। अग्रे कथयति प्रधीवदिति मूले पश्यन्तु। प्रधीवत् नाम प्रधिशब्दे यथा यण भवति तद्वद् अत्रापि अमिषसि ङौ च यणेव भवति इति भावः। सम्यक्। कथं? यद्यपि प्रधिशब्दः विस्तरेण अग्रे पठिष्यते, परन्तु तद्वत् तुलनां कुर्वन्नस्ति, तत्र कथयन्नस्ति। नाम व्याख्यातापि प्रधिशब्दविषये किञ्चित् पठिष्यमाणमपि विशेषम् अधुनैव कथयन्नस्ति, मूले उक्तम् इति कृत्वा। नाम प्रधिशब्दे यथा अमिषसि ङौ यणं भवति तद्वत् प्रकृते अपि इति भावः। कथयति प्रकृष्टं ध्यायतीति प्रधीः, एवं खलु। कथयति अग्रे ध्यायतेः सम्प्रसारणं च इति क्विपि। तत्र प्र इति उपसर्गपूर्वकात् ध्यै चिन्तायां कः धातुः? ध्यै, ऐकारान्तः ध्यै इति धातोः क्विप् प्रत्ययः क्रियते, सम्प्रसारणं च ध्याधातोः विधीयते। प्रध्या क्विप्। ध्या इत्यत्र यः यकारः वर्तते तस्य सम्प्रसारणम् इकारः भवति। कथयति अग्रे तदेव यकारस्य सम्प्रसारणम् इकारः, यः यकारः वर्तते तस्य सम्प्रसारणम् इकारः भवति। का स्थितिः जायते? प्रध इ आ क्विप्, ततः सम्प्रसारणाच्च इत्यनेन पूर्वरूपम् आकारः यः अस्ति सः इकारे एव सम्मिलितः भवति। का स्थितिः जायते? प्रधि क्विप्, प्रध इ क्विप् अर्थात् प्रधि क्विप्। हलः इति दीर्घः, हलः इत्यनेन दीर्घः भवति। प्रधी क्विप्, क्विपः सर्वलोपः भवति। प्रधी इति ईकारान्तः शब्दः सिद्धः भवति, एवं खलु। कथयति अस्य च ईकारान्तधातुत्वात्, नाम अत्र प्रधी इति शब्दे अन्ते यः धातुः वर्तते सः ईकारान्तः धातुः सम्प्रसारणादिना लब्धः वर्तते। पश्चात् समग्रस्य शब्दस्य कृदन्तत्वात् प्रातिपदिकत्वं सम्पन्नं, परन्तु तत्र तस्य प्रातिपदिकस्य एकदेशः धातोः सकाशादेव लब्धः अस्ति खलु। अतः ईकारान्तधातुत्वेन तत्र व्यवहारः क्रियते, एवं खलु। कथयति अस्य च, अस्य नामकस्य प्रधिशब्दस्य ईकारान्तधातुत्वात् अमिषसि ङौ च, नाम अमि परतः शसि च परतः ङौ च परतः एरनेकाचो इति यणादेशः, एरनेकाचः संयोगपूर्वस्य इत्यनेन यणादेशः भवति। अतः तत्रापि अमि परतः प्रध्यम् इति रूपं भवति, शसि परतः प्रध्यः इति रूपं भवति, ङौ च प्रद्धि इति रूपं भवति इति तत्र तद्वत् अत्रापि वातप्रमी इति शब्दस्य रूपाणि भवन्ति इति तेन सह तुलनां कृत्वा अत्र किञ्चित् अग्रे पठिष्यमाणप्रतिशब्दविशेषम् अपि अत्र स्मरन्नस्ति, स्मारितवान् च ग्रन्थकारः। समीचीनम्। इति क्विबन्तवातप्रमी शब्दविषये एषः विशेषः भवति। समीचीनम्। अग्रे वयं पठामः अधुना अग्रिमं विचारम्। अग्रिमः शब्दः अत्र दीर्घ ईकारान्तेषु अग्रिमः शब्दः इदानीम् उच्यमानः वर्तते। बह्व्य इति मूले पश्यन्तु। बह्व्यः श्रेयस्यः यस्य सः बहुश्रेयसी इति भवति। सम्यक्। अस्माभिः एतावता वातप्रमी इति एकः शब्दः पठितः अस्ति दीर्घ ईकारान्तेषु। सम्यक्। तस्यापि द्विधा व्युत्पत्तिभेदेन स्थलत्रये रूपभेदः दृष्टः। अमि शसि ङौ च, अर्थात् द्वितीया विभक्तेः एकवचने, बहुवचने च, सप्तमी विभक्तेः एकवचने च रूपेषु भेदः भवति।
अन्यत्र तु साम्यमेव अस्ति इति च अस्माभिः दृष्टम्। अधुना बहुश्रेयसी इत्यत्रापि कश्चन भेदः अस्माभिः द्रक्ष्यते। वातप्रमी इत्यस्य यथा रूपाणि वर्तन्ते तद्वत् अस्य बहुश्रेयसी इति बहुव्रीहि निष्पन्नस्य पदस्य रूपाणि न भवन्ति। अतः तदत्र सः अत्र विशेषः अस्ति उच्यमानः। किं तत्र मूले उक्तं बह्व्यः श्रेयस्यः यस्य सः बहुश्रेयसी। तत्र व्याख्याता कथयति बाह्वादिभ्यश्च इति ङीष्। श्रेयसी इति पदे बाह्वादिभ्यश्च इत्यनेन ङीष् भवति इति भावः। श्रेयस् इति शब्दः भवति बाह्वादिभ्यश्च इति न बह्वादिभ्यश्च इत्यनेन ङीष् भवति। श्रेयसी इति रूपं सिद्धं भवति। तत्र बहुव्रीहेः अलौकिकविग्रहः नैव लौकिकविग्रहः एषः। कः? बह्व्यः श्रेयसः यस्य निष्पन्नं रूपं तु बहुश्रेयसी इति, नाम अन्यपदार्थप्रधानत्वं तु अत्र वर्तते एव। बहुश्रेयसी इति रूपं साधनीयं वर्तते। बहुव्रीहेः अयं प्रसङ्गः। समीचीनं। तर्हि तत्र लौकिकविग्रहः कथं? बह्वी जस् श्रेयसी जस्। तत्र अनेकमन्यपदार्थ इत्यनेन बहुव्रीहि समासः प्रातिपदिकसंज्ञा सुब्लुक्। समीचीनम्। अतः तत्र बहुश्रेयसी इति लभ्यते। सम्यक्। बहुश्रेयसी इति प्रातिपदिकं लभ्यते। ततः सुप्रत्ययः भवति। सम्यक्। तस्य सुप्रत्ययस्य विसर्गः कर्तव्यः वा अथवा लोपः कर्तव्यः वा इति अस्ति विशेषः। मूले तु विसर्गः न दृश्यते। पुल्लिङ्गे अयं यदा बहुश्रेयसी कः? यस्य बह्व्यः श्रेयस्यः वर्तन्ते सः बहुश्रेयसी, न तु बहुश्रेयसीः इति। तर्हि मूले प्रयोगं दृष्ट्वा तु स्पष्टतया ज्ञायमानं वर्तते यत् प्रकृते सोर्लोपः जातः वर्तते। यथा स्त्रीलिङ्गे जायते। कथं? क्व? गौरी देवी भवति इत्यादिषु यथा हल्ङ्यादिना सोर्लोपः भवति तद्वत् प्रकृतेऽपि सोर्लोपः जातः वर्तते। परन्तु वातप्रमीः इत्यत्र तु लोपः न जातः। तर्हि प्रकृते कुतः लोपः जायमानः वर्तते इति विशेषः अस्माभिः अग्रे इदानीं पठनीयः वर्तते। व्याख्याता कथयति अग्रे श्रेयस्य इति, नाम विग्रहे बह्व्यः श्रेयस्यः इत्युक्तं खलु। श्रेयस्यः इत्यस्य अर्थं कथयन्नस्ति। अतिप्रशस्ताः इत्यर्थः। काः? स्त्रियः इत्यर्थः। अतिप्रशस्ताः स्त्रियः वर्तन्ते यस्य सः बहुश्रेयसी भवति इति भावः। सम्यक्। तत्र प्रशस्य इत्यस्मात् शब्दात् द्विवचनविभज्योपपदे तर्वीयसुनु इत्यनेन सूत्रेण ईयसुन् प्रत्ययः भवति। प्रशस्यस्य शः इत्यनेन प्रशस्य शब्दस्य स्थाने श्र इति आदेशः भवति। कथयन्नस्ति व्याख्याता। का स्थितिः जायते? श्र ईयस् एवं खलु। मेलनेन श्रेयस्। अग्रे कथयति उयितश्च इति ङीप्। उयितश्च इत्यनेन ङीप् भवति। श्रेयसी इति रूपं सिद्धं भवति। सम्यक्। ओहो, तर्हि पूर्वं श्रेयसी नाम आरम्भे यदुक्तं व्याख्यात्र बह्वादिभ्यश्च इति ङीष् नैव तद् श्रेयसे तस्मात् ङीष् न, परन्तु बहुशब्दात् बह्व्यः इत्यत्र ङीषं कथयन्नस्ति सः। बह्वी बह्व्यौ बह्व्यः। तत्र बहुशब्दात् बह्वादिभ्यश्च इत्यनेन ङीष् भवति। सः ङीष् तु बह्वी शब्दस्य विषये न तु श्रेयसी शब्दविषये। श्रेयसी शब्दविषये तु ङीबेव। केन? उगितश्च। यतः ईयसुन् इति प्रत्ययः उयित् अपि वर्तते। अतः उगितश्च इत्यनेन तत्र ङीप् प्रत्ययः भवति इति भावः। सम्यक्। अतः बहुश्रेयसी इति रूपं सिद्धं भवति। सम्यक्। इदानीं बहुश्रेयसी इत्यस्मात् पुल्लिङ्गे यः प्रयोगः साधितः वर्तते तत्र सोर्लोपः भवेत् वा न वा इति अग्रे विचारः कर्तव्यः वर्तते। तं च विमर्शं वयम् अग्रिमपाठे करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्य अस्माकं क्रमे एषः एकसप्ततितमः पाठः अथवा एकसप्ततः पाठः सम्पन्नः।